श्री सूर्याष्टोत्तर शतनाम स्तोत्रम्। भारद्वाज उवाच यः स्तुतो नामभिस्तेन सविता विश्वकर्मणा तान्यहं श्रोतुमिच्छामि वद सूत विवस्वतः। सूत उवाच तानि मे शृणु नामानि यः स्तुतो विश्वकर्मणा सविता तानि वक्ष्यामि सर्वपापहराणि ते। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्ड आशुगः हिरण्यगर्भः कपिलस्तपनो भास्करो रविः अग्निगर्भोदितिः पुत्रः शम्भुस्तिमिरनाशनः अंशुमानंशुमाली च तमोघ्नस्तेजसां निधिः आतपी मण्डली मृत्युः कपिलः सर्वतापनः हविर्विश्वो महातेजाः सर्वरत्नप्रभाकरः अंशुमाली तिमिरः ऋग्यजुस्सामभावितः प्राणाविष्करणो मित्रः सुप्रदीपो मनोजवः यज्ञेशो गोपतिः श्रीमान् भूतज्ञः क्लेशनाशनः अमित्रः शिवो हंसो नायकः प्रियदर्शनः शुद्धो विरोचनः केशी सहस्रांशुः प्रतरदनः धर्मरश्मिः पतङ्गश्च विशालो विश्वसंस्तुतः दुर्विज्ञेयगतिः शूरस्तेजो राशिर्महायशाः प्राजिष्णुर्ज्योतिषामीशो विजिष्णुर्विश्वभावनः प्रभविष्णुः प्रकाशात्मा ज्ञानराशिः प्रभाकरः आदित्यो विश्वदृग्यज्ञ कर्ता नेता यशस्करः विमलो वीर्यवानीशो योगज्ञो योगभावनः अमृतात्मा शिवो नित्यो वरेण्यो वरदः प्रभुः धनदः प्राणदः श्रेष्ठः कामदः कामरूपधृक् तरणिः शाश्वतः शास्ता शास्त्रज्ञस्तपनः यशयः वेदगर्भो विभुरवीरः शान्तः सावित्रिवल्लभः तेजो विश्वेश्वरो भरता लोकनाथो महेश्वरः महेन्द्रो वरुणो धाता विष्णुरग्निर्दिवाकरः एतैस्तु नामभिः सूर्यः स्तुतस्तेन महात्मना उवाच विश्वकर्माणं प्रसन्नो भगवान् रविः भ्रमिमारोप्य मामत्र मण्डलं मम शातय त्वदबुद्धिस्तं मया ज्ञातमेवमोष्ण्यं शमं व्रजेत् इत्युक्तो विश्वकर्मा च तथा स कृतवान् द्विजं शान्तोष्णः सविता तस्य दुहितुर्विश्वकर्मणः संज्ञायाश्चाभवद्विप्र भानुस्त्वष्टारमब्रवीत् त्वया यस्मा स्तुतोऽहं वै नाम्नामष्टशतेन च वरं वृणीष्व तस्मात् त्वमवरदोऽहं तवानघ इत्युक्तो भानुनासोऽथ विश्वकर्माब्रवीदिदं वरदो यदि मे देव वरमेतं प्रयच्छ मे एतैस्तु नामभिर्यस्त्वां नरः स्तोष्यति नित्यशः तस्य पापक्षयं देव कुरु भक्तस्य भास्करं तेनैव मुक्तो दिनकृत तथेति त्वष्टारमुक्ताविरराम भास्करः संज्ञां विशङ्कां रविमण्डलस्थितां कृत्वा जगामाथ रविं प्रसाद्य। भारद्वाज उवाच यः स्तुतो नामभिस्तेन सविता विश्वकर्मणा तान्यहं श्रोतुमिच्छामि वद सूत विवस्वतः। सूत उवाच तानि मे शृणु नामानि यः स्तुतो विश्वकर्मणा सविता तानि वक्ष्यामि सर्वपापहराणि ते। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्ड आशुगः हिरण्यगर्भः कपिलस्तपनो भास्करो रविः अग्निगर्भोदितिः पुत्रः
शम्भुस्तिमिरनाशनः अंशुमानंशुमाली च तमोघ्नस्तेजसां निधिः आतपी मण्डली मृत्युः कपिलः सर्वतापनः हविर्विश्वो महातेजाः सर्वरत्नप्रभाकरः अंशुमालीतिमिरः ऋग्यजुस्सामभावितः प्राणाविष्करणो मित्रः सुप्रदीपो मनोजवः यज्ञेशो गोपतिः श्रीमान् भूतज्ञः क्लेशनाशनः अमित्रः शिवो हंसो नायकः प्रियदर्शनः शुद्धो विरोचनः केशी सहस्रांशुः प्रतरदनः धर्मरश्मिः पतङ्गश्च विशालो विश्वसंस्तुतः दुर्विज्ञेयगतिः शूरस्तेजो राशिर्महायशाः प्राजिष्णुर्ज्योतिषामीशो विजिष्णुर्विश्वभावनः प्रभविष्णुः प्रकाशात्मा ज्ञानराशिः प्रभाकरः आदित्यो विश्वदृग्यज्ञ कर्ता नेता यशस्करः विमलो वीर्यवानीशो योगज्ञो योगभावनः अमृतात्मा शिवो नित्यो वरेण्यो वरदः प्रभुः धनदः प्राणदः श्रेष्ठः कामदः कामरूपधृक् तरणिः शाश्वतः शास्ता शास्त्रज्ञस्तपनः यशयः वेदगर्भो विभुरवीरः शान्तः सावित्रिवल्लभः तेजो विश्वेश्वरो भरता लोकनाथो महेश्वरः महेन्द्रो वरुणो धाता विष्णुरग्निर्दिवाकरः एतैस्तु नामभिः सूर्यः स्तुतस्तेन महात्मना उवाच विश्वकर्माणं प्रसन्नो भगवान् रविः भ्रमिमारोप्य मामत्र मण्डलं मम शातय त्वदबुद्धिस्तं मया ज्ञातमेवमोष्ण्यं शमं व्रजेत् इत्युक्तो विश्वकर्मा च तथा सकृतवान् द्विजं शान्तोष्णः सविता तस्य दुहितुर्विश्वकर्मणः संज्ञायाश्चाभवद्विप्र भानुस्त्वष्टारमब्रवीत् त्वया यस्मात् स्तुतोऽहं वै नाम्नामष्टशतेन च वरं वृणीष्व तस्मात् त्वमवरदोऽहं तवानघ इत्युक्तो भानुनासोऽथ विश्वकर्माब्रवीदिदं वरदो यदि मे देवा वरमेतं प्रयच्छ मे एतैस्तु नामभिर्यस्त्वां नरः स्तोष्यति नित्यशः तस्य पापक्षयं देव कुरु भक्तस्य भास्करं तेनैव मुक्तो दिनकृत तथेति त्वष्टारमुक्ताविरराम भास्करः संज्ञां विशङ्कां रविमण्डलस्थितां कृत्वा जगामाथ रविं प्रसाद्य भारद्वाज उवाच यः स्तुतो नामभिस्तेन सविता विश्वकर्मणा तान्यहं श्रोतुमिच्छामि वद सूत विवस्वतः सूत उवाच तानि मे शृणु नामानि यः स्तुतो विश्वकर्मणा सविता तानि वक्ष्यामि सर्वपापहराणि ते आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्ड आशुगः हिरण्यगर्भः कपिलस्तपनो भास्करो रविः अग्निगर्भोदितिः पुत्रः शम्भुस्तिमिरनाशनः अंशुमानंशुमाली च तमोघ्नस्तेजसां निधिः आतपी मण्डली मृत्युः कपिलः सर्वतापनः हविर्विश्वो महातेजाः सर्वरत्नप्रभाकरः अंशुमालीतिमिरः ऋग्यजुस्सामभावितः प्राणाविष्करणो मित्रः सुप्रदीपो मनोजवः यज्ञेशो गोपतिः श्रीमान् भूतज्ञः क्लेशनाशनः अमित्रः शिवो हंसो नायकः प्रियदर्शनः शुद्धो विरोचनः केशी सहस्रांशुः प्रतरदनः धर्मरश्मिः पतङ्गश्च
विशालो विश्वसंस्तुतः दुर्विज्ञेयगतिः शूरस् तेजो राशिर्महायशाः प्राजिष्णुर्ज्योतिषामीशो विजिष्णुर्विश्वभावनः प्रभविष्णुः प्रकाशात्मा ज्ञानराशिः प्रभाकरः आदित्यो विश्वदृग्यज्ञ कर्ता नेता यशस्करः विमलो वीर्यवानीशो योगज्ञो योगभावनः अमृतात्मा शिवो नित्यो वरेण्यो वरदः प्रभुः धनदः प्राणदः श्रेष्ठः कामदः कामरूपधृक् तरणिः शाश्वतः शास्ता शास्त्रज्ञस्तपनः यशयः वेदगर्भो विभुरवीरः शान्तः सावित्रिवल्लभः तेजो विश्वेश्वरो भरता लोकनाथो महेश्वरः महेन्द्रो वरुणो धाता विष्णुरग्निर्दिवाकरः एतैस्तु नामभिः सूर्यः स्तुतस्तेन महात्मना उवाच विश्वकर्माणं प्रसन्नो भगवान् रविः भ्रमिमारोप्य मामत्र मण्डलं मम शातय त्वदबुद्धिस्तं मया ज्ञातमेवमोष्ण्यं शमं व्रजेत् इत्युक्तो विश्वकर्मा च तथा स कृतवान् द्विजं शान्तोष्णः सविता तस्य दुहितुर्विश्वकर्मणः संज्ञायाश्चाभवद्विप्र भानुस्त्वष्टारमब्रवीत् त्वया यस्मात् स्तुतोऽहं वै नाम्नामष्टशतेन च वरं वृणीष्व तस्मात् त्वमवरदोऽहं तवानघ इत्युक्तो भानुनासोऽथ विश्वकर्माब्रवीदिदं वरदो यदि मे देवा वरमेतं प्रयच्छ मे एतैस्तु नामभिर्यस्त्वां नरः स्तोष्यति नित्यशः तस्य पापक्षयं देव कुरु भक्तस्य भास्करं तेनैव मुक्तो दिनकृत तथेति त्वष्टारमुक्ताविरराम भास्करः संज्ञां विशङ्कां रविमण्डलस्थितां कृत्वा जगामाथ रविं प्रसाद्य भारद्वाज उवाच यः स्तुतो नामभिस्तेन सविता विश्वकर्मणा तान्यहं श्रोतुमिच्छामि वद सूत विवस्वतः सूत उवाच तानि मे शृणु नामानि यः स्तुतो विश्वकर्मणा सविता तानि वक्ष्यामि सर्वपापहराणि ते आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्ड आशुगः हिरण्यगर्भः कपिलस्तपनो भास्करो रविः अग्निगर्भोदितिः पुत्रः शम्भुस्तिमिरनाशनः अंशुमानंशुमाली च तमोघ्नस्तेजसां निधिः आतपी मण्डली मृत्युः कपिलः सर्वतापनः हविर्विश्वो महातेजाः सर्वरत्नप्रभाकरः अंशुमाली तिमिरः ऋग्यजुस्सामभावितः प्राणाविष्करणो मित्रः सुप्रदीपो मनोजवः यज्ञेशो गोपतिः श्रीमान् भूतज्ञः क्लेशनाशनः अमित्रः शिवो हंसो नायकः प्रियदर्शनः शुद्धो विरोचनः केशी सहस्रांशुः प्रतरदनः धर्मरश्मिः पतङ्गश्च विशालो विश्वसंस्तुतः दुर्विज्ञेयगतिः शूरस् तेजो राशिर्महायशाः प्राजिष्णुर्ज्योतिषामीशो विजिष्णुर्विश्वभावनः प्रभविष्णुः प्रकाशात्मा ज्ञानराशिः प्रभाकरः आदित्यो विश्वदृग्यज्ञ कर्ता नेता यशस्करः विमलो वीर्यवानीशो योगज्ञो योगभावनः अमृतात्मा शिवो नित्यो वरेण्यो वरदः प्रभुः धनदः प्राणदः श्रेष्ठः कामदः कामरूपधृक् तरणिः शाश्वतः शास्ता शास्त्रज्ञस्तपनः यशयः वेदगर्भो विभुरवीरः
शान्तः सावित्रिवल्लभः तेजो विश्वेश्वरो भरता लोकनाथो महेश्वरः महेन्द्रो वरुणो धाता विष्णुरग्निर्दिवाकरः एतैस्तु नामभिः सूर्यः स्तुतस्तेन महात्मना उवाच विश्वकर्माणं प्रसन्नो भगवान् रविः भ्रमिमारोप्य मामत्र मण्डलं मम शातय त्वदबुद्धिस्तं मया ज्ञातमेवमोष्ण्यं शमं व्रजेत् इत्युक्तो विश्वकर्मा च तथा स कृतवान् द्विजः शान्तोष्णः सविता तस्य दुहितुर्विश्वकर्मणः संज्ञायाश्चाभवद्विप्र भानुस्त्वष्टारमब्रवीत् त्वया यस्मात् स्तुतोऽहं वै नाम्नामष्टशतेन च वरं वृणीष्व तस्मात् त्वमवरदोऽहं तवानघ इत्युक्तो भानुनासोऽथ विश्वकर्माब्रवीदिदं वरदो यदि मे देव वरमेतं प्रयच्छ मे एतैस्तु नामभिर्यस्त्वां नरः स्तोष्यति नित्यशः तस्य पापक्षयं देव कुरु भक्तस्य भास्करम् तेनैव मुक्तो दिनकृत तथेति त्वष्टारमुक्ताविरराम भास्करः संज्ञां विशङ्कां रविमण्डलस्थितां कृत्वा जगामाथ रविं प्रसाद्य भारद्वाज उवाच यः स्तुतो नामभिस्तेन सविता विश्वकर्मणा तान्यहं श्रोतुमिच्छामि वद सूत विवस्वतः सूत उवाच तानि मे शृणु नामानि यः स्तुतो विश्वकर्मणा सविता तानि वक्ष्यामि सर्वपापहराणि ते आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्ड आशुगः हिरण्यगर्भः कपिलस्तपनो भास्करो रविः अग्निगर्भोदितिः पुत्रः शम्भुस्तिमिरनाशनः अंशुमानंशुमाली च तमोघ्नस्तेजसां निधिः आतपी मण्डली मृत्युः कपिलः सर्वतापनः हविर्विश्वो महातेजाः सर्वरत्नप्रभाकरः अंशुमालीतिमिरः ऋग्यजुस्सामभावितः प्राणाविष्करणो मित्रः सुप्रदीपो मनोजवः यज्ञेशो गोपतिः श्रीमान् भूतज्ञः क्लेशनाशनः अमित्रः शिवो हंसो नायकः प्रियदर्शनः शुद्धो विरोचनः केशी सहस्रांशुः प्रतरदनः धर्मरश्मिः पतङ्गश्च विशालो विश्वसंस्तुतः दुर्विज्ञेयगतिः शूरस्तेजो राशिर्महायशाः प्राजिष्णुर्ज्योतिषामीशो विजिष्णुर्विश्वभावनः प्रभविष्णुः प्रकाशात्मा ज्ञानराशिः प्रभाकरः आदित्यो विश्वदृग्यज्ञ कर्ता नेता यशस्करः विमलो वीर्यवानीशो योगज्ञो योगभावनः अमृतात्मा शिवो नित्यो वरेण्यो वरदः प्रभुः धनदः प्राणदः श्रेष्ठः कामदः कामरूपधृक् तरणिः शाश्वतः शास्ता शास्त्रज्ञस्तपनः यशयः वेदगर्भो विभुरवीरः शान्तः सावित्रिवल्लभः तेजो विश्वेश्वरो भरता लोकनाथो महेश्वरः महेन्द्रो वरुणो धाता विष्णुरग्निर्दिवाकरः एतैस्तु नामभिः सूर्यः स्तुतस्तेन महात्मना उवाच विश्वकर्माणं प्रसन्नो भगवान् रविः भ्रमिमारोप्य मामत्र मण्डलं मम शातय त्वदबुद्धिस्तं मया ज्ञातमेवमोष्ण्यं शमं व्रजेत् इत्युक्तो विश्वकर्मा च तथा स कृतवान् द्विजः शान्तोष्णः सविता तस्य दुहितुर्विश्वकर्मणः संज्ञायाश्चाभवद्विप्र
भानुस्त्वष्टारमब्रवीत् त्वया यस्मात् स्तुतोऽहं वै नाम्नामष्टशतेन च वरं वृणीष्व तस्मात् त्वमवरदोऽहं तवानघ इत्युक्तो भानुनासोऽथ विश्वकर्माब्रवीदिदं वरदो यदि मे देवा वरमेतं प्रयच्छ मे एतैस्तु नामभिर्यस्त्वां नरः स्तोष्यति नित्यशः तस्य पापक्षयं देव कुरु भक्तस्य भास्करं तेनैव मुक्तो दिनकृत तथेति त्वष्टारमुक्ताविरराम भास्करः संज्ञां विशङ्कां रविमण्डलस्थितां कृत्वा जगामाथ रविं प्रसाद्य। भारद्वाज उवाच यः स्तुतो नामभिस्तेन सविता विश्वकर्मणा तान्यहं श्रोतुमिच्छामि वद सूत विवस्वतः। सूत उवाच तानि मे शृणु नामानि यः स्तुतो विश्वकर्मणा सविता तानि वक्ष्यामि सर्वपापहराणि ते। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्ड आशुगः हिरण्यगर्भः कपिलस्तपनो भास्करो रविः अग्निगर्भोदितिः पुत्रः शम्भुस्तिमिरनाशनः अंशुमानंशुमाली च तमोघ्नस्तेजसां निधिः आतपी मण्डली मृत्युः कपिलः सर्वतापनः हविर्विश्वो महातेजाः सर्वरत्नप्रभाकरः अंशुमालीतिमिरः ऋग्यजुस्सामभावितः प्राणाविष्करणो मित्रः सुप्रदीपो मनोजवः यज्ञेशो गोपतिः श्रीमान् भूतज्ञः क्लेशनाशनः अमित्रः शिवो हंसो नायकः प्रियदर्शनः शुद्धो विरोचनः केशी सहस्रांशुः प्रतरदनः धर्मरश्मिः पतङ्गश्च विशालो विश्वसंस्तुतः दुर्विज्ञेयगतिः शूरस्तेजो राशिर्महायशाः प्राजिष्णुर्ज्योतिषामीशो विजिष्णुर्विश्वभावनः प्रभविष्णुः प्रकाशात्मा ज्ञानराशिः प्रभाकरः आदित्यो विश्वदृग्यज्ञ कर्ता नेता यशस्करः विमलो वीर्यवानीशो योगज्ञो योगभावनः अमृतात्मा शिवो नित्यो वरेण्यो वरदः प्रभुः धनदः प्राणदः श्रेष्ठः कामदः कामरूपधृक् तरणिः शाश्वतः शास्ता शास्त्रज्ञस्तपनः यशयः वेदगर्भो विभुरवीरः शान्तः सावित्रिवल्लभः तेजो विश्वेश्वरो भरता लोकनाथो महेश्वरः महेन्द्रो वरुणो धाता विष्णुरग्निर्दिवाकरः एतैस्तु नामभिः सूर्यः स्तुतस्तेन महात्मना उवाच विश्वकर्माणं प्रसन्नो भगवान् रविः भ्रमिमारोप्य मामत्र मण्डलं मम शातय त्वदबुद्धिस्तं मया ज्ञातमेवमोष्ण्यं शमं व्रजेत् इत्युक्तो विश्वकर्मा च तथा स कृतवान् द्विजं शान्तोष्णः सविता तस्य दुहितुर्विश्वकर्मणः संज्ञायाश्चाभवद्विप्र भानुस्त्वष्टारमब्रवीत् त्वया यस्मात् स्तुतोऽहं वै नाम्नामष्टशतेन च वरं वृणीष्व तस्मात् त्वमवरदोऽहं तवानघ इत्युक्तो भानुनासोऽथ विश्वकर्माब्रवीदिदं वरदो यदि मे देवा वरमेतं प्रयच्छ मे एतैस्तु नामभिर्यस्त्वां नरः स्तोष्यति नित्यशः तस्य पापक्षयं देव कुरु भक्तस्य भास्करं तेनैव मुक्तो दिनकृत तथेति त्वष्टारमुक्ताविरराम भास्करः संज्ञां विशङ्कां रविमण्डलस्थितां कृत्वा जगामाथ रविं प्रसाद्य।
भारद्वाज उवाच यः स्तुतो नामभिस्तेन सविता विश्वकर्मणा तान्यहं श्रोतुमिच्छामि वद सूत विवस्वतः। सूत उवाच तानि मे शृणु नामानि यः स्तुतो विश्वकर्मणा सविता तानि वक्ष्यामि सर्वपापहराणि ते। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् तिमिरोन्मथनः शम्भुः त्वष्टा मार्तण्ड आशुगः हिरण्यगर्भः कपिलस्तपनो भास्करो रविः अग्निगर्भोदितिः पुत्रः शम्भुस्तिमिरनाशनः अंशुमानंशुमाली च तमोघ्नस्तेजसां निधिः आतपी मण्डली मृत्युः कपिलः सर्वतापनः हविर्विश्वो महातेजाः सर्वरत्नप्रभाकरः अंशुमाली तिमिरः ऋग्यजुस्सामभावितः प्राणाविष्करणो मित्रः सुप्रदीपो मनोजवः यज्ञेशो गोपतिः श्रीमान् भूतज्ञः क्लेशनाशनः अमित्रः शिवो हंसो नायकः प्रियदर्शनः शुद्धो विरोचनः केशी सहस्रांशुः प्रतरदनः धर्मरश्मिः पतङ्गश्च विशालो विश्वसंस्तुतः दुर्विज्ञेयगतिः शूरस्तेजो राशिर्महायशाः प्राजिष्णुर्ज्योतिषामीशो विजिष्णुर्विश्वभावनः प्रभविष्णुः प्रकाशात्मा ज्ञानराशिः प्रभाकरः आदित्यो विश्वदृग्यज्ञ कर्ता नेता यशस्करः विमलो वीर्यवानीशो योगज्ञो योगभावनः अमृतात्मा शिवो नित्यो वरेण्यो वरदः प्रभुः धनदः प्राणदः श्रेष्ठः कामदः कामरूपधृक् तरणिः शाश्वतः शास्ता शास्त्रज्ञस्तपनः यशयः वेदगर्भो विभुरवीरः शान्तः सावित्रिवल्लभः तेजो विश्वेश्वरो भरता लोकनाथो महेश्वरः महेन्द्रो वरुणो धाता विष्णुरग्निर्दिवाकरः एतैस्तु नामभिः सूर्यः स्तुतस्तेन महात्मना उवाच विश्वकर्माणं प्रसन्नो भगवान् रविः भ्रमिमारोप्य मामत्र मण्डलं मम शातय त्वदबुद्धिस्तं मया ज्ञातमेवमोष्ण्यं शमं व्रजेत् इत्युक्तो विश्वकर्मा च तथा सकृतवान् द्विजं शान्तोष्णः सविता तस्य दुहितुर्विश्वकर्मणः संज्ञायाश्चाभवद्विप्र भानुस्त्वष्टारमब्रवीत् त्वया यस्मात् स्तुतोऽहं वै नाम्नामष्टशतेन च वरं वृणीष्व तस्मात् त्वमवरदोऽहं तवानघ इत्युक्तो भानुनासोऽथ विश्वकर्माब्रवीदिदं वरदो यदि मे देवा वरमेतं प्रयच्छ मे एतैस्तु नामभिर्यस्त्वां नरः स्तोष्यति नित्यशः तस्य पापक्षयं देव कुरु भक्तस्य भास्करं तेनैव मुक्तो दिनकृत तथेति त्वष्टारमुक्ताविरराम भास्करः संज्ञां शङ्कां रविमण्डलस्थितां कृत्वा जगामाथ रविं प्रसाद्य। भारद्वाज उवाच यः स्तुतो नामभिस्तेन सविता विश्वकर्मणा तान्यहं श्रोतुमिच्छामि वद सूत विवस्वतः। सूत उवाच तानि मे शृणु नामानि यः स्तुतो विश्वकर्मणा सविता तानि वक्ष्यामि सर्वपापहराणि ते। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् तिमिरोन्मथनः शम्भुः त्वष्टा मार्तण्ड आशुगः हिरण्यगर्भः कपिलस्तपनो भास्करो रविः अग्निगर्भोदितिः पुत्रः शम्भुस्तिमिरनाशनः
अंशुमानंशुमाली च तमोघ्नस्तेजसां निधिः आतपी मंडली मृत्युः कपिलः सर्वतापनः हविर्विश्वो महातेजाः सर्वरत्नप्रभाकरः अंशुमालीतिमिरः ऋग्यजुस्सामभावितः प्राणाविष्करणो मित्रः सुप्रदीपो मनोजवः यज्ञेशो गोपतिः श्रीमान् भूतज्ञः क्लेशनाशनः अमित्रः शिवो हंसो नायकः प्रियदर्शनः शुद्धो विरोचनः केशी सहस्रांशुः प्रतरदनः धर्मरश्मिः पतङ्गश्च विशालो विश्वसंस्तुतः दुर्विज्ञेयगतिः शूरस्तेजो राशिर्महायशाः प्राजिष्णुर्ज्योतिषामीशो विजिष्णुर्विश्वभावनः प्रभविष्णुः प्रकाशात्मा ज्ञानराशिः प्रभाकरः आदित्यो विश्वदृग्यज्ञ कर्ता नेता यशस्करः विमलो वीर्यवानीशो योगज्ञो योगभावनः अमृतात्मा शिवो नित्यो वरेण्यो वरदः प्रभुः धनदः प्राणदः श्रेष्ठः कामदः कामरूपधृक् तरणिः शाश्वतः शास्ता शास्त्रज्ञस्तपनः यशयः वेदगर्भो विभुरवीरः शान्तः सावित्रिवल्लभः तेजो विश्वेश्वरो भरता लोकनाथो महेश्वरः महेन्द्रो वरुणो धाता विष्णुरग्निर्दिवाकरः एतैस्तु नामभिः सूर्यः स्तुतस्तेन महात्मना उवाच विश्वकर्माणं प्रसन्नो भगवान् रविः भ्रमिमारोप्य मामत्र मण्डलं मम शातय त्वदबुद्धिस्तं मया ज्ञातमेवमोष्ण्यं शमं व्रजेत् इत्युक्तो विश्वकर्मा च तथा स कृतवान् द्विजं शान्तोष्णः सविता तस्य दुहितुर्विश्वकर्मणः संज्ञायाश्चाभवद्विप्र भानुस्त्वष्टारमब्रवीत् त्वया यस्मात् स्तुतोऽहं वै नाम्नामष्टशतेन च वरं वृणीष्व तस्मात् त्वमवरदोऽहं तवानघ इत्युक्तो भानुनासोऽथ विश्वकर्माब्रवीदिदं वरदो यदि मे देवा वरमेतं प्रयच्छ मे एतैस्तु नामभिर्यस्त्वां नरः स्तोष्यति नित्यशः तस्य पापक्षयं देव कुरु भक्तस्य भास्करं तेनैव मुक्तो दिनकृत तथेति त्वष्टारमुक्ताविरराम भास्करः संज्ञां विशङ्कां रविमण्डलस्थितां कृत्वा जगामाथ रविं प्रसाद्य भारद्वाज उवाच यः स्तुतो नामभिस्तेन सविता विश्वकर्मणा तान्यहं श्रोतुमिच्छामि वद सूत विवस्वतः सूत उवाच तानि मे शृणु नामानि यः स्तुतो विश्वकर्मणा सविता तानि वक्ष्यामि सर्वपापहराणि ते आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्ड आशुगः हिरण्यगर्भः कपिलस्तपनो भास्करो रविः अग्निगर्भोदितिः पुत्रः शम्भुस्तिमिरनाशनः अंशुमानंशुमाली च तमोघ्नस्तेजसां निधिः आतपी मंडली मृत्युः कपिलः सर्वतापनः हविर्विश्वो महातेजाः सर्वरत्नप्रभाकरः अंशुमालीतिमिरः ऋग्यजुस्सामभावितः प्राणाविष्करणो मित्रः सुप्रदीपो मनोजवः यज्ञेशो गोपतिः श्रीमान् भूतज्ञः क्लेशनाशनः अमित्रः शिवो हंसो नायकः प्रियदर्शनः शुद्धो विरोचनः केशी सहस्रांशुः प्रतरदनः धर्मरश्मिः पतङ्गश्च विशालो विश्वसंस्तुतः
दुर्विज्ञेय गतिः शूरस्तेजो राशिर्महायशाः प्राजिष्णुर्ज्योतिषामीशो विजिष्णुर्विश्वभावनः प्रभविष्णुः प्रकाशात्मा ज्ञानराशिः प्रभाकरः आदित्यो विश्वदृग्यज्ञ कर्ता नेता यशस्करः विमलो वीर्यवानीशो योगज्ञो योगभावनः अमृतात्मा शिवो नित्यो वरेण्यो वरदः प्रभुः धनदः प्राणदः श्रेष्ठः कामदः कामरूपधृक् तरणिः शाश्वतः शास्ता शास्त्रज्ञस्तपनः यशयः वेदगर्भो विभुरवीरः शान्तः सावित्रिवल्लभः तेजो विश्वेश्वरो भरता लोकनाथो महेश्वरः महेन्द्रो वरुणो धाता विष्णुरग्निर्दिवाकरः एतैस्तु नामभिः सूर्यः स्तुतस्तेन महात्मना उवाच विश्वकर्माणं प्रसन्नो भगवान् रविः भ्रमिमारोप्य मामत्र मण्डलं मम शातय त्वदबुद्धिस्तं मया ज्ञातमेवमोष्ण्यं शमं व्रजेत् इत्युक्तो विश्वकर्मा च तथा स कृतवान् द्विजं शान्तोष्णः सविता तस्य दुहितुर्विश्वकर्मणः संज्ञायाश्चाभवद्विप्र भानुस्त्वष्टारमब्रवीत् त्वया यस्मात् स्तुतोऽहं वै नाम्नामष्टशतेन च वरं वृणीष्व तस्मात् त्वमवरदोऽहं तवानघ इत्युक्तो भानुनासोऽथ विश्वकर्माब्रवीदिदं वरदो यदि मे देव वरमेतं प्रयच्छ मे एतैस्तु नामभिर्यस्त्वां नरः स्तोष्यति नित्यशः तस्य पापक्षयं देव कुरु भक्तस्य भास्करं तेनैव मुक्तो दिनकृत तथेति त्वष्टारमुक्ताविरराम भास्करः संज्ञां विशङ्कां रविमण्डलस्थितां कृत्वा जगामाथ रविं प्रसाद्य भारद्वाज उवाच यः स्तुतो नामभिस्तेन सविता विश्वकर्मणा तान्यहं श्रोतुमिच्छामि वद सूत विवस्वतः सूत उवाच तानि मे शृणु नामानि यः स्तुतो विश्वकर्मणा सविता तानि वक्ष्यामि सर्वपापहराणि ते आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्ड आशुगः हिरण्यगर्भः कपिलस्तपनो भास्करो रविः अग्निगर्भोदितिः पुत्रः शम्भुस्तिमिरनाशनः अंशुमानंशुमाली च तमोघ्नस्तेजसां निधिः आतपी मण्डली मृत्युः कपिलः सर्वतापनः हविर्विश्वो महातेजाः सर्वरत्नप्रभाकरः अंशुमालीतिमिरः ऋग्यजुस्सामभावितः प्राणाविष्करणो मित्रः सुप्रदीपो मनोजवः यज्ञेशो गोपतिः श्रीमान् भूतज्ञः क्लेशनाशनः अमित्रः शिवो हंसो नायकः प्रियदर्शनः शुद्धो विरोचनः केशी सहस्रांशुः प्रतरदनः धर्मरश्मिः पतङ्गश्च विशालो विश्वसंस्तुतः दुर्विज्ञेय गतिः शूरस्तेजो राशिर्महायशाः प्राजिष्णुर्ज्योतिषामीशो विजिष्णुर्विश्वभावनः प्रभविष्णुः प्रकाशात्मा ज्ञानराशिः प्रभाकरः आदित्यो विश्वदृग्यज्ञ कर्ता नेता यशस्करः विमलो वीर्यवानीशो योगज्ञो योगभावनः अमृतात्मा शिवो नित्यो वरेण्यो वरदः प्रभुः धनदः प्राणदः श्रेष्ठः कामदः कामरूपधृक् तरणिः शाश्वतः शास्ता शास्त्रज्ञस्तपनः यशयः वेदगर्भो विभुरवीरः शान्तः सावित्रिवल्लभः
ध्येयो विश्वेश्वरो भरता लोकनाथो महेश्वरः महेन्द्रो वरुणो धाता विष्णुरग्निर्दिवाकरः एतैस्तु नामभिः सूर्यः स्तुतस्तेन महात्मना उवाच विश्वकर्माणं प्रसन्नो भगवान् रविः भ्रमिमारोप्य मामत्र मण्डलं मम शातय त्वदबुद्धिस्तं मया ज्ञातमेवमोष्ण्यं शमं व्रजेत् इत्युक्तो विश्वकर्मा च तथा सकृतवान् द्विजं शान्तोष्णः सविता तस्य दुहितुर्विश्वकर्मणः संज्ञायाश्चाभवद्विप्र भानुस्त्वष्टारमब्रवीत् त्वया यस्मात् स्तुतोऽहं वै नाम्नामष्टशतेन च वरं वृणीष्व तस्मात् त्वमवरदोऽहं तवानघ इत्युक्तो भानुनासोऽथ विश्वकर्माब्रवीदिदं वरदो यदि मे देवा वरमेतं प्रयच्छ मे एतैस्तु नामभिर्यस्त्वां नरः स्तोष्यति नित्यशः तस्य पापक्षयं देव कुरु भक्तस्य भास्करं तेनैव मुक्तो दिनकृत तथेति त्वष्टारमुक्ता विरराम भास्करः संज्ञां विशङ्कां रविमण्डलस्थितां कृत्वा जगामाथ रविं प्रसाद्य भारद्वाज उवाच यः स्तुतो नामभिस्तेन सविता विश्वकर्मणा तान्यहं श्रोतुमिच्छामि वद सूत विवस्वतः सूत उवाच तानि मे शृणु नामानि यः स्तुतो विश्वकर्मणा सविता तानि वक्ष्यामि सर्वपापहराणि ते आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्ड आशुगः हिरण्यगर्भः कपिलस्तपनो भास्करो रविः अग्निगर्भोदितिः पुत्रः शम्भुस्तिमिरनाशनः अंशुमानंशुमाली च तमोघ्नस्तेजसां निधिः आतपी मण्डली मृत्युः कपिलः सर्वतापनः हविर्विश्वो महातेजाः सर्वरत्नप्रभाकरः अंशुमालीतिमिरः ऋग्यजुस्सामभावितः प्राणाविष्करणो मित्रः सुप्रदीपो मनोजवः यज्ञेशो गोपतिः श्रीमान् भूतज्ञः क्लेशनाशनः अमित्रः शिवो हंसो नायकः प्रियदर्शनः शुद्धो विरोचनः केशी सहस्रांशुः प्रतरदनः धर्मरश्मिः पतङ्गश्च विशालो विश्वसंस्तुतः दुर्विज्ञेयगतिः शूरस्तेजो राशिर्महायशाः प्राजिष्णुर्ज्योतिषामीशो विजिष्णुर्विश्वभावनः प्रभविष्णुः प्रकाशात्मा ज्ञानराशिः प्रभाकरः आदित्यो विश्वदृग्यज्ञ कर्ता नेता यशस्करः विमलो वीर्यवानीशो योगज्ञो योगभावनः अमृतात्मा शिवो नित्यो वरेण्यो वरदः प्रभुः धनदः प्राणदः श्रेष्ठः कामदः कामरूपधृक् तरणिः शाश्वतः शास्ता शास्त्रज्ञस्तपनः यशयः वेदगर्भो विभुरवीरः शान्तः सावित्रिवल्लभः ध्येयो विश्वेश्वरो भरता लोकनाथो महेश्वरः महेन्द्रो वरुणो धाता विष्णुरग्निर्दिवाकरः एतैस्तु नामभिः सूर्यः स्तुतस्तेन महात्मना उवाच विश्वकर्माणं प्रसन्नो भगवान् रविः भ्रमिमारोप्य मामत्र मण्डलं मम शातय त्वदबुद्धिस्तं मया ज्ञातमेवमोष्ण्यं शमं व्रजेत् इत्युक्तो विश्वकर्मा च तथा सकृतवान् द्विजं शान्तोष्णः सविता तस्य दुहितुर्विश्वकर्मणः संज्ञायाश्चाभवद्विप्र भानुस्त्वष्टारमब्रवीत्
त्वया यस्मात् स्तुतोऽहं वै नाम्नामष्टशतेन च वरं वृणीष्व तस्मात् त्वमवरदोऽहं तवानघ इत्युक्तो भानुनासोऽथ विश्वकर्माब्रवीदिदं वरदो यदि मे देव वरमेतं प्रयच्छ मे एतैस्तु नामभिर्यस्त्वां नरः स्तोष्यति नित्यशः तस्य पापक्षयं देव कुरु भक्तस्य भास्करं तेनैव मुक्तो दिनकृत तथेति त्वष्टारमुक्ताविरराम भास्करः संज्ञां विशङ्कां रविमण्डलस्थितां कृत्वा जगामाथ रविं प्रसाद्य। भारद्वाज उवाच यः स्तुतो नामभिस्तेन सविता विश्वकर्मणा तान्यहं श्रोतुमिच्छामि वद सूत विवस्वतः। सूत उवाच तानि मे शृणु नामानि यः स्तुतो विश्वकर्मणा सविता तानि वक्ष्यामि सर्वपापहराणि ते। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्ड आशुगः हिरण्यगर्भः कपिलस्तपनो भास्करो रविः अग्निगर्भोदितिः पुत्रः शम्भुस्तिमिरनाशनः अंशुमानंशुमाली च तमोघ्नस्तेजसां निधिः आतपी मण्डली मृत्युः कपिलः सर्वतापनः हविर्विश्वो महातेजाः सर्वरत्नप्रभाकरः अंशुमाली तिमिरः ऋग्यजुस्सामभावितः प्राणाविष्करणो मित्रः सुप्रदीपो मनोजवः यज्ञेशो गोपतिः श्रीमान् भूतज्ञः क्लेशनाशनः अमित्रः शिवो हंसो नायकः प्रियदर्शनः शुद्धो विरोचनः केशी सहस्रांशुः प्रतरदनः धर्मरश्मिः पतङ्गश्च विशालो विश्वसंस्तुतः दुर्विज्ञेयगतिः शूरस्तेजो राशिर्महायशाः प्राजिष्णुर्ज्योतिषामीशो विजिष्णुर्विश्वभावनः प्रभविष्णुः प्रकाशात्मा ज्ञानराशिः प्रभाकरः आदित्यो विश्वदृग्यज्ञ कर्ता नेता यशस्करः विमलो वीर्यवानीशो योगज्ञो योगभावनः अमृतात्मा शिवो नित्यो वरेण्यो वरदः प्रभुः धनदः प्राणदः श्रेष्ठः कामदः कामरूपधृक् तरणिः शाश्वतः शास्ता शास्त्रज्ञस्तपनः यशयः वेदगर्भो विभुरवीरः शान्तः सावित्रिवल्लभः तेजो विश्वेश्वरो भरता लोकनाथो महेश्वरः महेन्द्रो वरुणो धाता विष्णुरग्निर्दिवाकरः एतैस्तु नामभिः सूर्यः स्तुतस्तेन महात्मना उवाच विश्वकर्माणं प्रसन्नो भगवान् रविः भ्रमिमारोप्य मामत्र मण्डलं मम शातय त्वदबुद्धिस्तं मया ज्ञातमेवमोष्ण्यं शमं व्रजेत् इत्युक्तो विश्वकर्मा च तथा स कृतवान् द्विजं शान्तोष्णः सविता तस्य दुहितुर्विश्वकर्मणः संज्ञायाश्चाभवद्विप्र भानुस्त्वष्टारमब्रवीत् त्वया यस्मात् स्तुतोऽहं वै नाम्नामष्टशतेन च वरं वृणीष्व तस्मात् त्वमवरदोऽहं तवानघ इत्युक्तो भानुनासोऽथ विश्वकर्माब्रवीदिदं वरदो यदि मे देव वरमेतं प्रयच्छ मे एतैस्तु नामभिर्यस्त्वां नरः स्तोष्यति नित्यशः तस्य पापक्षयं देव कुरु भक्तस्य भास्करं तेनैव मुक्तो दिनकृत तथेति त्वष्टारमुक्ताविरराम भास्करः संज्ञां विशङ्कां रविमण्डलस्थितां कृत्वा जगामाथ रविं प्रसाद्य। भारद्वाज उवाच
यः स्तुतो नामभिस्तेन सविता विश्वकर्मणा तान्यहं श्रोतुमिच्छामि वद सूत विवस्वतः। सूत उवाच तानि मे शृणु नामानि यः स्तुतो विश्वकर्मणा सविता तानि वक्ष्यामि सर्वपापहराणि ते। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्ड आशुगः हिरण्यगर्भः कपिलस्तपनो भास्करो रविः अग्निगर्भोदितिः पुत्रः शम्भुस्तिमिरनाशनः अंशुमानंशुमाली च तमोघ्नस्तेजसां निधिः आतपी मण्डली मृत्युः कपिलः सर्वतापनः हविर्विश्वो महातेजाः सर्वरत्नप्रभाकरः अंशुमालीतिमिरः ऋग्यजुस्सामभावितः प्राणाविष्करणो मित्रः सुप्रदीपो मनोजवः यज्ञेशो गोपतिः श्रीमान् भूतज्ञः क्लेशनाशनः अमित्रः शिवो हंसो नायकः प्रियदर्शनः शुद्धो विरोचनः केशी सहस्रांशुः प्रतरदनः धर्मरश्मिः पतङ्गश्च विशालो विश्वसंस्तुतः दुर्विज्ञेयगतिः शूरस्तेजो राशिर्महायशाः प्राजिष्णुर्ज्योतिषामीशो विजिष्णुर्विश्वभावनः प्रभविष्णुः प्रकाशात्मा ज्ञानराशिः प्रभाकरः आदित्यो विश्वदृग्यज्ञ कर्ता नेता यशस्करः विमलो वीर्यवानीशो योगज्ञो योगभावनः अमृतात्मा शिवो नित्यो वरेण्यो वरदः प्रभुः धनदः प्राणदः श्रेष्ठः कामदः कामरूपधृक् तरणिः शाश्वतः शास्ता शास्त्रज्ञस्तपनः यशयः वेदगर्भो विभुरवीरः शान्तः सावित्रिवल्लभः तेजो विश्वेश्वरो भरता लोकनाथो महेश्वरः महेन्द्रो वरुणो धाता विष्णुरग्निर्दिवाकरः एतैस्तु नामभिः सूर्यः स्तुतस्तेन महात्मना उवाच विश्वकर्माणं प्रसन्नो भगवान् रविः भ्रमिमारोप्य मामत्र मण्डलं मम शातय त्वदबुद्धिस्तं मया ज्ञातमेवमोष्ण्यं शमं व्रजेत् इत्युक्तो विश्वकर्मा च तथा सकृतवान् द्विजं शान्तोष्णः सविता तस्य दुहितुर्विश्वकर्मणः संज्ञायाश्चाभवद्विप्र भानुस्त्वष्टारमब्रवीत् त्वया यस्मात् स्तुतोऽहं वै नाम्नामष्टशतेन च वरं वृणीष्व तस्मात् त्वमवरदोऽहं तवानघ इत्युक्तो भानुनासोऽथ विश्वकर्माब्रवीदिदं वरदो यदि मे देवा वरमेतं प्रयच्छ मे एतैस्तु नामभिर्यस्त्वां नरः स्तोष्यति नित्यशः तस्य पापक्षयं देव कुरु भक्तस्य भास्करं तेनैव मुक्तो दिनकृत तथेति त्वष्टारमुक्ताविरराम भास्करः संज्ञां विशङ्कां रविमण्डलस्थितां कृत्वा जगामाथ रविं प्रसाद्य। भारद्वाज उवाच यः स्तुतो नामभिस्तेन सविता विश्वकर्मणा तान्यहं श्रोतुमिच्छामि वद सूत विवस्वतः। सूत उवाच तानि मे शृणु नामानि यः स्तुतो विश्वकर्मणा सविता तानि वक्ष्यामि सर्वपापहराणि ते। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्ड आशुगः हिरण्यगर्भः कपिलस्तपनो भास्करो रविः अग्निगर्भोदितिः पुत्रः शम्भुस्तिमिरनाशनः अंशुमानंशुमाली च
तमोघ्नस्तेजसां निधिः आतपी मण्डली मृत्युः कपिलः सर्वतापनः हविर्विश्वो महातेजाः सर्वरत्नप्रभाकरः अंशुमालीतिमिरः ऋग्यजुस्सामभावितः प्राणाविष्करणो मित्रः सुप्रदीपो मनोजवः यज्ञेशो गोपतिः श्रीमान् भूतज्ञः क्लेशनाशनः अमित्रः शिवो हंसो नायकः प्रियदर्शनः शुद्धो विरोचनः केशी सहस्रांशुः प्रतरदनः धर्मरश्मिः पतङ्गश्च विशालो विश्वसंस्तुतः दुर्विज्ञेयगतिः शूरस्तेजो राशिर्महायशाः प्राजिष्णुर्ज्योतिषामीशो विजिष्णुर्विश्वभावनः प्रभविष्णुः प्रकाशात्मा ज्ञानराशिः प्रभाकरः आदित्यो विश्वदृग्यज्ञ कर्ता नेता यशस्करः विमलो वीर्यवानीशो योगज्ञो योगभावनः अमृतात्मा शिवो नित्यो वरेण्यो वरदः प्रभुः धनदः प्राणदः श्रेष्ठः कामदः कामरूपधृक् तरणिः शाश्वतः शास्ता शास्त्रज्ञस्तपनः यशयः वेदगर्भो विभुरवीरः शान्तः सावित्रिवल्लभः तेजो विश्वेश्वरो भरता लोकनाथो महेश्वरः महेन्द्रो वरुणो धाता विष्णुरग्निर्दिवाकरः एतैस्तु नामभिः सूर्यः स्तुतस्तेन महात्मना उवाच विश्वकर्माणं प्रसन्नो भगवान् रविः भ्रमिमारोप्य मामत्र मण्डलं मम शातय त्वदबुद्धिस्तं मया ज्ञातमेवमोष्ण्यं शमं व्रजेत् इत्युक्तो विश्वकर्मा च तथा स कृतवान् द्विजः शान्तोष्णः सविता तस्य दुहितुर्विश्वकर्मणः संज्ञायाश्चाभवद्विप्र भानुस्त्वष्टारमब्रवीत् त्वया यस्मात् स्तुतोऽहं वै नाम्नामष्टशतेन च वरं वृणीष्व तस्मात् त्वमवरदोऽहं तवानघ इत्युक्तो भानुनासोऽथ विश्वकर्माब्रवीदिदं वरदो यदि मे देव वरमेतं प्रयच्छ मे एतैस्तु नामभिर्यस्त्वां नरः स्तोष्यति नित्यशः तस्य पापक्षयं देव कुरु भक्तस्य भास्करं तेनैव मुक्तो दिनकृत तथेति त्वष्टारमुक्ताविरराम भास्करः संज्ञां विशङ्कां रविमण्डलस्थितां कृत्वा जगामाथ रविं प्रसाद्य भारद्वाज उवाच यः स्तुतो नामभिस्तेन सविता विश्वकर्मणा तान्यहं श्रोतुमिच्छामि वद सूत विवस्वतः सूत उवाच तानि मे शृणु नामानि यः स्तुतो विश्वकर्मणा सविता तानि वक्ष्यामि सर्वपापहराणि ते आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्ड आशुगः हिरण्यगर्भः कपिलस्तपनो भास्करो रविः अग्निगर्भोदितिः पुत्रः शम्भुस्तिमिरनाशनः अंशुमानंशुमाली च तमोघ्नस्तेजसां निधिः आतपी मण्डली मृत्युः कपिलः सर्वतापनः हविर्विश्वो महातेजाः सर्वरत्नप्रभाकरः अंशुमालीतिमिरः ऋग्यजुस्सामभावितः प्राणाविष्करणो मित्रः सुप्रदीपो मनोजवः यज्ञेशो गोपतिः श्रीमान् भूतज्ञः क्लेशनाशनः अमित्रः शिवो हंसो नायकः प्रियदर्शनः शुद्धो विरोचनः केशी सहस्रांशुः प्रतरदनः धर्मरश्मिः पतङ्गश्च विशालो विश्वसंस्तुतः दुर्विज्ञेयगतिः शूरस्तेजो
तेजो राशिर्महायशाः प्राजिष्णुर्ज्योतिषामीशो विजिष्णुर्विश्वभावनः प्रभविष्णुः प्रकाशात्मा ज्ञानराशिः प्रभाकरः आदित्यो विश्वदृग्यज्ञ कर्ता नेता यशस्करः विमलो वीर्यवानीशो योगज्ञो योगभावनः अमृतात्मा शिवो नित्यो वरेण्यो वरदः प्रभुः धनदः प्राणदः श्रेष्ठः कामदः कामरूपधृक् तरणिः शाश्वतः शास्ता शास्त्रज्ञस्तपनः यशयः वेदगर्भो विभुरवीरः शान्तः सावित्रिवल्लभः तेजो विश्वेश्वरो भरता लोकनाथो महेश्वरः महेन्द्रो वरुणो धाता विष्णुरग्निर्दिवाकरः एतैस्तु नामभिः सूर्यः स्तुतस्तेन महात्मना उवाच विश्वकर्माणं प्रसन्नो भगवान् रविः भ्रमिमारोप्य मामत्र मण्डलं मम शातय त्वदबुद्धिस्तं मया ज्ञातमेवमोष्ण्यं शमं व्रजेत् इत्युक्तो विश्वकर्मा च तथा सकृतवान् द्विजं शान्तोष्णः सविता तस्य दुहितुर्विश्वकर्मणः संज्ञायाश्चाभवद्विप्र भानुस्त्वष्टारमब्रवीत् त्वया यस्मात् स्तुतोऽहं वै नाम्नामष्टशतेन च वरं वृणीष्व तस्मात् त्वमवरदोऽहं तवानघ इत्युक्तो भानुनासोऽथ विश्वकर्माब्रवीदिदं वरदो यदि मे देवा वरमेतं प्रयच्छ मे एतैस्तु नामभिर्यस्त्वां नरः स्तोष्यति नित्यशः तस्य पापक्षयं देव कुरु भक्तस्य भास्करम् तेनैव मुक्तो दिनकृत तथेति त्वष्टारमुक्ताविरराम भास्करः संज्ञां विशङ्कां रविमण्डलस्थितां कृत्वा जगामाथ रविं प्रसाद्य भारद्वाज उवाच यः स्तुतो नामभिस्तेन सविता विश्वकर्मणा तान्यहं श्रोतुमिच्छामि वद सूत विवस्वतः सूत उवाच तानि मे शृणु नामानि यः स्तुतो विश्वकर्मणा सविता तानि वक्ष्यामि सर्वपापहराणि ते आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्ड आशुगः हिरण्यगर्भः कपिलस्तपनो भास्करो रविः अग्निगर्भोदितिः पुत्रः शम्भुस्तिमिरनाशनः अंशुमानंशुमाली च तमोघ्नस्तेजसां निधिः आतपी मण्डली मृत्युः कपिलः सर्वतापनः हविर्विश्वो महातेजाः सर्वरत्नप्रभाकरः अंशुमालीतिमिरः ऋग्यजुस्सामभावितः प्राणाविष्करणो मित्रः सुप्रदीपो मनोजवः यज्ञेशो गोपतिः श्रीमान् भूतज्ञः क्लेशनाशनः अमित्रः शिवो हंसो नायकः प्रियदर्शनः शुद्धो विरोचनः केशी सहस्रांशुः प्रतरदनः धर्मरश्मिः पतङ्गश्च विशालो विश्वसंस्तुतः दुर्विज्ञेयगतिः शूरस्तेजो राशिर्महायशाः प्राजिष्णुर्ज्योतिषामीशो विजिष्णुर्विश्वभावनः प्रभविष्णुः प्रकाशात्मा ज्ञानराशिः प्रभाकरः आदित्यो विश्वदृग्यज्ञ कर्ता नेता यशस्करः विमलो वीर्यवानीशो योगज्ञो योगभावनः अमृतात्मा शिवो नित्यो वरेण्यो वरदः प्रभुः धनदः प्राणदः श्रेष्ठः कामदः कामरूपधृक् तरणिः शाश्वतः शास्ता शास्त्रज्ञस्तपनः यशयः वेदगर्भो विभुरवीरः शान्तः सावित्रिवल्लभः तेजो विश्वेश्वरो भरता
लोकनाथो महेश्वरः महेन्द्रो वरुणो धाता विष्णुरग्निर्दिवाकरः एतैस्तु नामभिः सूर्यः स्तुतस्तेन महात्मना उवाच विश्वकर्माणं प्रसन्नो भगवान् रविः भ्रमिमारोप्य मामत्र मण्डलं मम शातय त्वदबुद्धिस्तं मया ज्ञातमेवमोष्ण्यं शमं व्रजेत् इत्युक्तो विश्वकर्मा च तथा स कृतवान् द्विजं शान्तोष्णः सविता तस्य दुहितुर्विश्वकर्मणः संज्ञायाश्चाभवद्विप्र भानुस्त्वष्टारमब्रवीत् त्वया यस्मात् स्तुतोऽहं वै नाम्नामष्टशतेन च वरं वृणीष्व तस्मात् त्वमवरदोऽहं तवानघ इत्युक्तो भानुनासोऽथ विश्वकर्माब्रवीदिदं वरदो यदि मे देव वरमेतं प्रयच्छ मे एतैस्तु नामभिर्यस्त्वां नरः स्तोष्यति नित्यशः तस्य पापक्षयं देव कुरु भक्तस्य भास्करं तेनैव मुक्तो दिनकृत तथेति त्वष्टारमुक्ताविरराम भास्करः संज्ञां विशङ्कां रविमण्डलस्थितां कृत्वा जगामाथ रविं प्रसाद्य